प्रयद्वास्त्रिष्टुभमिषं मरुतो विप्रो अक्षरल् विपर्पते शुरा यथाः यदङ्गतविषीयवो यामं शुभ्रा अचिध्वं निपर्पताः अहासताः उदीरयन्त वायुभिर्वाश्रासा कृष्णिमातरा धुक्षन्दपिप्युषीमिषं वपन्ति मरुतोमिहं प्रवेपयन्ति पर्वतान् यद्यामय्यान्ति वायुभिः नियद्यामायवो गिरिर्निसिन्धवो विधर्मणेः महेशुष्माये मिरेः युष्मः उनक्तमूतये युष्मान्दिवाहवामहेः युष्मान् प्रयत्याध्वरेः उदुत्येः अरुणप्सवश्चित्रायामेभिरीरतेः वाश्राः अधिष्णुनादिवाः सृजन्ति रश्मिमोजसा पन्थां सूर्याययातवेः ते भानुभिर्वितस्थिरेः इमां मे मरुतो गिरमिमं स्तोममृभुक्षणाः इमं मे वनताहवम् त्रीणि सरांसि प्रश्नयो दुदुह्रे वज्रिणे मधु उत्सङ्गवन्धमुद्रिणं मरुतो यद्धवो दिवस्सुं नायन्तो हवामहेः आतून उपगन्धनाः यूयं हिष्ठा सुदानवो रुद्रा ऋभुक्षणोदमे उत प्रचेतसो मदे आनो रयिं मदच्युतं पुरुक्षुं विश्वधायसं इयर्ता मरुतो दिवाः अधीवयद्गिरीणायामं शुभ्रा अचिध्वं सुवानैर्मन्दध्व इन्दुभिः एतावतश्चिदेषां सुम्नं भिक्षेतमर्त्या अदाभ्यस्य मन्मभिः ये द्रप्साः इव रोदसीधमन्त्यनुवृष्टिभिः उत्सन्दुहन्तो अक्षितम् उदुस्वानेभिरीरत उद्रथैरुदुवायुभिः उल्स्तोमयी कृष्णिमातराः येनावतुर्पशय्यदुञ्येन कण्वन्धनस्पृतं राये सुतस्य धीमहि इमाः उवस्सुदानवो घृतन्नपि प्युषीरिषा वर्धान् काण्वस्य मन्मभिः क्व नूनं सुदानवो मदथा वृक्तबर्हिषाः ब्रह्मा को वः सपर्यतीः न हिष्मयद्धवः पुराः स्तोमेभिर्वृक्तबर्हिषाः शर्धा कृतस्य जिन्वथः समुत्ये महतीरपः संक्षोणी समुसूर्यम् संवज्रं पर्वशो दधुः विवृत्रं पर्वशो ययुर्विपर्वताः अराजिना चक्राणावृष्णिपौंस्यम् अनुत्रितस्य युध्यतशुष्ममावन्नुत क्रतुम् अन्विन्द्रं वृत्रतूर्येः विद्युद्धस्ताः अभिद्यवशिप्राशीर्षन्हिरण्ययी
शुभ्राः व्यञ्जतश्रियेः उशनायल्परावत उक्ष्णोरन्ध्रमयातनाः द्यौर्नचक्रदद्भियाः आनोमखस्य दावनेश्वैर्हिरण्यपाणिभिः आनोमखस्य दावनेश्वैर्हिरण्यपाणिभिः देवास उपगन्धनाः यदेषां पृषतीरथे प्रष्टिर्वहति रोहितः यान्ति शुभ्रारिणन्नपाः सुषोमे शर्यणावत्याहार्जीके पस्त्यावती ययुर्निचक्रया नरा कदा गच्छाथ मरुत इत्था विप्रं हवमानम् मार्टीकेभिर्नाधमानम् कथनूनं कथ प्रियो यदिन्द्रमजहातनाः को वः सखित्वा ओहतेः सहोषुणो वज्रहस्तैः कण्वासोः अग्निं मरुद्भिः स्तुषे हिरण्यवाशीभिः ओषु वृष्णा प्रयज्यूनानप्यसे सुविताय ववृत्याञ्चित्रवाजान् गिरयश्चिन्निजिहते परशानासो मन्यमानाः पर्वताश्चिन्नियेमिरेः आक्ष्णया वानो वहन्त्यन्तरिक्षेण पततः धातारस्तुवते वया अग्निरिहि जानि पूर्व्यश्छन्दो न सूरो अर्चिषाः ते भानुभिर्वितस्थिरेः।